ॐ जय శ్రీ మహాగం గణపతయే నమః. ఓం నమో జై శ్రీమన్నారాయణ. ఇవాళ మనము శ్రీ విష్ణు సహస్ర పారాయణంలోని 61 నుండి 65 శ్లోకముల వరకు విని నేర్చుకుందాము. Today we will try to hear the shlokas number 61 till 65 from Lord Sri Vishnu Sahasranamam and learn them. Sudhanva खण्डपरशुः दारुणो द्रविणप्रदः दिवः स्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः। त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः सान्तो निष्ठासान्तिः परायणम्। शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। ॐ नमो जय श्रीमन्नारायण।